श्री लक्ष्मी नृसिंह मन्त्राणि। ॐ तदस्य प्रियमभिपाथो अस्य नरो यत्र देवयवो मदन्ति उरुक्रमस्य सखि बन्धुरित्था विष्णोः पदे परमे मध्व उत्सः प्रदद्विष्णुस्तवते वीर्याय मृगो न भीमः कुचरो गिरिष्ठाः यस्योरिषु त्रिषु विक्रमणेषु अधिक्षिजन्ति भुवनानि विश्वा कामस्तदग्रे समवर्तताधि मनसो रेतः प्रथमं यदासीत् सतो बन्धुमसति निरविन्दन् हृदि प्रदीश्या कवयो मनीषा स्तुहि श्रुतं गर्तसदन्युवानं मृगन्न भीमुमुपहन्तुमुग्रम् मृडाचरित्रे सिंहस्तवानो अन्यन्ते अस्मन्निवपन्तु सेनाः यतो वीरः कर्मण्यः सुदक्षो युक्तग्रावा जायते देवकामः यस्मान्न जातः परो अन्यो अस्ति य आविवेश भुवनानि विश्वा प्रजापतिः प्रजया संविदानस्त्रीणि ज्योतिगुंषि स च ते सषोडशी सविता प्रसविता दीप्तो दीपयन् दीप्यमानः ज्वलं ज्वलिता तपन् वितपन् सन्तपन् रोचनो रोचमानः शोभनः शोभमानः कल्याणः एकः पुरस्ताद्य इदं बभूव यतो बभूव भुवनस्य गोपाः यमप्येति भुवनगुंसा अम्पराये नमामि तमहं सर्वतोमुखम् भीषास्मात्वातः पवते भीषोदेति सूर्यः भीषास्मादग्निश्चेन्द्रश्च मृत्युर्धावति पञ्चमजिति भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंशस्तनूभिः यशेम देवहितं यदायुः य आत्मदा बलदा यस्य विश्व उपासते प्रशिषं यस्य देवाः यस्य छायामृतं यो मृत्युः कस्मै देवाय हविषा विधेम अहमस्मि प्रथमजारुतास्य पूर्वं देवेभ्यो अमृतस्य नाबाहि यो मा ददाति स इदेव मा वाह अहमन्नमन्नमदन्तमाद्मि अहं विश्वं भुवनमभ्यभवाम् सुवर्णज्योतिः सैं पाहि यरुजीषि तरुत्रः श्रियं लक्ष्मीमौ बलामम्बिकां गां षष्ठीं जयामिन्द्रसेनेत्युदाहुः तां विद्यां ब्रह्मयोनिगुं सरूपां तामिहायुषे शरणं प्रपद्ये हगुंसशुचिषद्वसुरन्तरिक्षसद्धोता वेदिषदतिथिर्दुरो न सत् दृषद्वरसधृतसद्व्योमसदब्जा गोजारुतजा अद्रिजारुतं बृहत् ऋचो अक्षरे परमे व्योमन् यस्मिन् देवा अधिविश्वे निषेदुः यस्तन्न वेद किमृचा करिष्यति ययिस्तद्विदुस्त इमे समासते। ॐ भूर्लक्ष्मीर्भुवर्लक्ष्मीः सुवः कालकर्णी तन्नो महालक्ष्मीः प्रचोदयात्। ॐ नृसिंहाय विद्महे वज्रनखाय धीमहि तन्नः सिंहः प्रचोदयात्। तद्विष्णोः परमं पदगुं सदा पश्यन्ति सूरयः दिवेव चक्षुराततम्। तद्विप्रासो विपन्यवो जागृवागुंसः समिन्धते विष्णोर्यत्परमं पदम्। संस्तभ्य सिंहं स्वसुतान् गुणार्धान् संयोज्य शृङ्गैर्ऋषभस्य हत्वा वश्यां स्फुरन्तीमसतीं निपीड्य सम्भक्ष्य सिंहेन स एष वीरः। शृङ्गप्रोतान् पदा स्पृष्ट्वा हत्वा तामग्रसत्स्वयम् नत्वा च बहुधा दृष्ट्वा नृसिंहः स्वयमुद्बभौ। शृङ्गेष्वशृङ्गं संयोज्य सिंहं शृङ्गेषु योजयेत्। शृङ्गाभ्यां शृङ्गमाबध्य त्रयो देवा उदासते। शृङ्गं शृङ्गार्धमाकृष्य शृङ्गेणानेन योजयेत्। शृङ्गमेनं परे शृङ्गे तमतेनापि योजयेत्। ओतमोतेन जानो यादनुज्ञातारमान्तरम् अनुज्ञामद्वयं लब्ध्वा उपद्रष्टारमाव्रजेत्। ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युं नमाम्यहम्। ॐ उं ॐ यो वै नृसिंहो देवो भगवान् यश्च ब्रह्मा तस्मै वै नमो नमः। ॐ ग्रं ॐ यो वै नृसिंहो देवो भगवान् यश्च विष्णुस्तस्मै वै नमो नमः। ॐ वीं ॐ यो वै नृसिंहो देवो भगवान् यश्च महेश्वरस्तस्मै वै नमो नमः। ॐ रं ॐ यो वै नृसिंहो देवो भगवान् यश्च पुरुषस्तस्मै वै नमो नमः। ॐ मं ॐ यो वै नृसिंहो देवो भगवान् यश्च ईश्वरस्तस्मै वै नमो नमः। ॐ हां ॐ यो वै नृसिंहो देवो भगवान् या सरस्वती तस्मै वै नमो नमः। ॐ विं ॐ यो वै नृसिंहो देवो भगवान् या श्रीस्तस्मै वै नमो नमः। ॐ ष्णुं ॐ यो वै नृसिंहो देवो भगवान् या गौरी तस्मै वै नमो नमः। ॐ ज्वं ॐ यो वै नृसिंहो देवो भगवान् याः प्रकृतिस्तस्मै वै नमो नमः। ॐ लं ॐ यो वै नृसिंहो देवो भगवान् या विद्या तस्मै वै नमो नमः। ॐ तं ॐ यो वै नृसिंहो देवो भगवान् यशोङ्कारस्तस्मै वै नमो नमः। ॐ सं ॐ यो वै नृसिंहो देवो भगवान् याश्चतस्रोर्धमात्रास्तस्मै वै नमो नमः। ॐ वं ॐ यो वै नृसिंहो देवो भगवान् ये च वेदाः साङ्गाः सशाखाः तस्मै वै नमो नमः। ॐ तों ॐ यो वै नृसिंहो देवो भगवान् ये पञ्चाग्नयस्तस्मै वै नमो नमः। ॐ।